ପବିତ୍ର ବୈଶାଖ ପୂର୍ଣ୍ଣମୀ ଅବସରରେ ପୁରୁଷୋତ୍ତମ ଜଗନ୍ନାଥ ଚେତନା ଅଧିଷ୍ଠାତା ଏବଂ ଗୋପାଳପୁର ଜଗନ୍ନାଥ ମନ୍ଦିର ପରିଚାଳନା କମିଟିର ମିଳିତ ଆନୁକୂଲ୍ୟରେ 114ତମ ଗୋପାଳପୁର ସମୁଦ୍ର ଆଳତୀ ବେଳାଭୂମିରେ ଅନୁଷ୍ଠିତ ହୋଇଯାଇଛି। ଏଥିରେ ବରୁଣ ପୂଜା ସହ ଆଳତୀ ଏବଂ ଆଧ୍ୟାତ୍ମିକ ସଙ୍ଗୀତ କାର୍ଯ୍ୟକ୍ରମ ଅନୁଷ୍ଠିତ ହୋଇଥିଲା। କାର୍ଯ୍ୟକ୍ରମରେ ପୁରୁଷୋତ୍ତମ ଜଗନ୍ନାଥ ଚେତନାର ସଭାପତି ପଦ୍ମଚରଣ ଦାସ, ସମାଜସେବୀ ପଞ୍ଚୁ ବେହେରା, ବତୀଘର ଅଧିକାରୀ ଏସ୍.କେ. ପାଢ଼ୀ, ବିନୋଦ ଦାସ, ଗାଣ୍ଡୁଚରଣ ପାତ୍ର, ବାପୁଜୀ ଅଧିକାରୀ, ଉତ୍କଳ ସମାଜ ରାଜ୍ୟ ସମ୍ପାଦକ ସୌରସ ରଞ୍ଜନ ପଟ୍ଟନାୟକ, ସୂର୍ଯ୍ୟ ପାତ୍ରଙ୍କ ସମେତ ବହୁ ଭକ୍ତ ଏବଂ ପର୍ଯ୍ୟଟକ ଉପସ୍ଥିତ ଥିଲେ। Bureau report, breaking news. पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवी पवित्रमासनं कुरु। वसुदेहमगर्भासि शेषस्य परिशायिनीः पूजार्थे देहि मे स्थानं गृहाणार्घ्यधरित्रि मे। वामे गुरुभ्यो नमः, परमगुरुभ्यो नमः, परागुरुभ्यो नमः, परमेष्टिगुरुभ्यो नमः। दक्षिणे गणेशाय नमः, अग्रे दुर्गाय नमः, पृष्ठे क्षेत्रपालाय नमः, शिरसि महेश्वराभ्यां नमः, कण्ठे सरस्वत्यै नमः, हृदि परमात्मने नमः, नाभौ वराहाय नमः, सम्मुखे भगवन् श्री वरुणाय नमो नमः। ॐ भूर्भुवः सुदर्शनमन्त्रस्य ऐरवधन ऋषिः त्रिशुलछन्दः श्रीचक्ररूपे हरिर्देवताः तालत्रय दिग्बन्धने विनियोगः अर्धे मध्ये उद्धे तालत्रयं दत्त्वा पूर्वादिक्रमेण इन्द्राय नमः, अग्नये नमः, जमाय नमः, निरुतय नमः, वरुणाय नमः, वायव्ये नमः, उत्तरे पुरुष कुबेराय नमः, ईशानाय नमः, ऊर्ध्वे ब्रह्मणे नमः, अधो अनन्ताय नमः। ॐ हस्ते पुष्पाञ्जलिं गृहीत्वा ॐ इन्द्र भुरस्वः इन्द्रमा पातु दिग्प्रभे अग्निर्जाम् अग्निदेवता जम्मे जमकारकाले भवन्त्यः। ॐ जलबिम्बाय विद्महे मीनरूपाय धीमहि तन्नो जल प्रचोदयात्। ॐ जलबिम्बाय विद्महे मीनरूपाय धीमहि तन्नो जल प्रचोदयात्। ॐ जलबिम्बाय विद्महे मीनरूपाय धीमहि तन्नो जल प्रचोदयात्। ततः पात्रोपरि शङ्खमुद्रा, चक्रमुद्रा, योनिमुद्राभिरक्ष्यः। ॐ आपो हिष्ठामयो भुवस्तानूर्जे दधातन महेरणाय चक्षसे योगस्य वतमो रस तस्य भाजयते हनः उषतीरिवमातरः। ॐ विद्या वेदी समाप्यते बहिर्षा बहिरिन्द्रियौ जुपेन जुपमाप्नोति प्रणितोरग्निरग्निना। ॐ भूर्भुवः तददीपं ବ୍ଲକର ଅଧ୍ୟକ୍ଷା ସିଏ ଆଜି ସମ୍ମାନିତ କରିବେ ଆମର ରାମଧେନୁ ସଂସ୍କୃତ ବିଦ୍ୟାଳୟର ଛାତ୍ର ଶ୍ରୀ ଅମିତ ଚୌଧୁରୀ ଶର୍ମାଙ୍କୁ। ମଞ୍ଚାସୀନ ସମସ୍ତ ଅତିଥିଙ୍କୁ ମୋର ସୁସ୍ୱାଗତ ଆଉ ଜଗନ୍ନାଥ ଚେତନାର ଯେତିକି ସବୁ ଅଛନ୍ତି, ସମସ୍ତଙ୍କୁ ମୋର ନମନ। ଜଗନ୍ନାଥ ସମସ୍ତଙ୍କୁ ଅଚିରେ ଆରୋଗ୍ୟ କରନ୍ତୁ। ଆଉ ଆଜିର ଏଇ ମଞ୍ଚରେ ଗୀତ ବୋଲିବାକୁ ମୋତେ ଭଜନଟିଏ ସ୍ଥାନ ଦେଇଥିବାରୁ ସମସ୍ତଙ୍କୁ ମୁଁ ଧନ୍ୟବାଦ ଜଣାଉଛି। ଆସନ୍ତୁ ଶୁଣିବା ଗୋଟେ ସଙ୍ଗୀତ। ପାଦରେ ନୁପୁର, ନୁପୁରେ ଘୁଙ୍ଗୁର, ପାଦରେ ନୁପୁର, ନୁପୁରେ ଘୁଙ୍ଗୁର, ଘୁଙ୍ଗୁର ମରୁଣୁ ଝୁଣୁ, ମଧୁର ମଧୁର ମୋହନ ମୁରଲି ଅଧୀର ମୋ ଶୁଣୁ ଶୁଣୁ, ଆୟ ହାୟ ରେ ଅଧୀର ମୋ ଶୁଣୁ ଶୁଣୁ। ନୟନେ ସପନ, ସପନେ ମୋହନ। अक्षतेन अर्चितमस्तु। तत नैवेद्य संस्कारः। ॐ प्रेक्षणं प्रोक्षणं सेवा। ओंकार से परब्रह्म जय नीलाद्रिमण्डनम संकर्षण सुभद्रिका चक्रराज सुदर्शनम। ओंकार श्री परम ब्रह्म, ओंकार श्री परम ब्रह्म। यज्ञं वस्तु हियावासः। ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा। परमपदब्जो सदा पश्यन्तु सूरयाः गुरुपशुराजुता। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। महाप्रभु की, बलभद्र भैया की, चक्रराज सुदर्शन की।